गणेशपुराणं क्रीडाखण्ड षट्षष्टितमोऽध्यायः सिद्धीनां पराभवः। कवच शारदा रौद्रकेतुश्च रात्रौ देवान्तकं सुतम् एकाकिनं निरीक्ष्यैनं नालिङ्ग्यं च समोचतुः आच्छादयन्तं वदनं व्रीडितं भृशविह्वलम् अभाषमाणं कम्पन्तं वातयुक्तमिव द्रुमम्। पितोवाच किमर्थं वदसेनैव स्वामवस्थां तु मुकवत् ईप्सितं सदयिष्यामि यत्नात्रैलोक्ये दुर्लभम्। कवच पीत्वा भागामृतं तस्य सावधानमनासुतः उवाच पितरं मातुर्निकटे निर्विशङ्कया। पुत्रवोच भवदाज्ञां गृहीत्वैव योद्धुं यातो विनायकम् शरैराशीविषाकारैरसङ्ख्यैर्नाशितासुराः प्रवर्तिता असृङ्नद्यो भग्नासेनातो काश्यपी तत एका महाकृत्या दरीवक्त्रा नभस्पृशी करालकेशी पातालचरणा पर्वतस्तना आगता देवसेनाया रक्षणार्थं ममान्तिकम् खड्गेन निहता सा तु विव्यथेनैव किञ्चन निक्षिप्ता सर्वसेना मे तया तातदरीभगे भक्षयन्त्येव सर्वाणि शस्त्राणि शरसञ्चयान् सा मां भगे विनिक्षिप्य याता देवं विनायकम् स्निग्धत्वात् तद्भगस्याहं चलितपतितो भुवि महान्धकारे न ज्ञातः पलाय गृहमागतः स्नात्वा नदीजले तत् व्रीडितोऽधो मुखस्ततः कवच एवं पुत्रवच श्रुत्वा रौद्रकेतुर्जगादतम् उपायं ते वदाम्येकं न चिन्तां कर्तुमर्हसि ततो मुहूर्तमालोक्य ददौ तस्मै महामनुम् अघोरस्य स बीजं तम् उवाच जनकः पुनः शिवं ध्यात्वा च सम्पूज्य कुर्वन् उष्टाणमुत्तमम् होमं च तर्पणं विप्र भोजनं च दशांशतः शिवे प्रसन्ने कुण्डाद्धि तुरङ्गो निस्सरिष्यति तमारुह्य व्रजरणं जयं प्राप्स्यसि निश्चितम्। कवच एवं पितुर्वच श्रुत्वा प्राह पुत्रो मुदा च तम् उपदेशकृतः सम्यक् विधिमस्य ब्रवीतु मे ततो लोकं निवार्यैव जग्मतुर्गृहमध्यतः उभावारक्
रक्तवसनो रक्तपुष्पाणि सन्नीय शिवं पुपूजतुस्तदा अनुष्ठानं बहुदिनं चक्रतु परमादरात् अनुष्ठानं बहुदिनं चक्रतु परमादरात् अनुष्ठाने समाप्ते तु कुण्डं चक्रतुरादरात् षट्कोणं लक्षणैर्युक्तं मेखलायोनिसंयुतं तत्राग्निं विधिवत्स्थाप्य पात्राणि च यथाविधि पञ्चप्रेतासनगतो जुहोस्तौ हविस्तदा स्वजानुभागमांसानि चित्वा च भक्तितः अश्रुघृतेन मांसेन तृप्तो भूत्पावकस्तदा दशांशहोमे जाते तु पुपूजे वह्निदेवता बलिदानं चकाराशु चित्वा पुत्रशिरस्तदा तेन पूर्णाहुतिं चक्रे विससर्जाथ पावकम् ईश्वरस्य प्रसादेन पुत्रोऽस्य पूर्ववद्भव ब्राह्मणान् भोजयामास तर्पणान्ते यथाविधि ततो रात्र्यां व्यतीतायामुदिते च दिवाकरे ददर्श तुरगं कृष्णं स्निग्धांगं बलवत्तरम् मनोजवं हेषितेन कंपयन्तं जगत्त्रयं पुपूज परया भक्त्या नीराज्यैनं यथाविधि अलङ्कृत्यालङ्करणैर्मणिमुक्तामयै शुभैः नमस्कृत्य द्विजान् सम्यक् पितरं परिगृह्य च आशिषोऽथ समारोह्य तमश्वं स सुरान्तकः शेषसेनां समादाय ययौ शेषं प्रकम्पयन् शस्त्रास्त्रैकवचैशूलैर्भाति सेना धनुशरैः आससाद रणस्तम्भं तथा सह सुरान्तकः क्रन्दत्सु सर्वसैन्येषु सन्त्रस्ता देववाहिनी व्याप्ते तु राजसा व्योम्नि न प्राज्ञायत किञ्चन पुनरप्यागतो दैत्यः सद्यः सेनाभिघातकः सिद्धिसेनाचराश्चैव प्राद्रवन् दुःखिताभृशम् दृष्ट्वा रणागतं तं तु सिद्धिसेना समुत्थिता हेषाभिसिंहनादैश्च नादयन्ति दिगन्तरम् ततः शस्त्रप्रहारैश्च विजग्नोरितरेतरम् सहस्वप्रहरामीति प्रबोध्य जग्नोरोजसा भुवि जानुं विनिक्षिप्य शराणाशिवेशोपमान् आकर्णं धनुराकृष्य युयधुस्ते परस्परम् खेटानि चान्तरे कृत्वा युयुधुश्चापरे तदा स्मृत्वा पूर्वप्रहारं च परिजघ्नुश्च केचन पूर्ववैरमनुस्मृत्य रिपुंश्चक्रे विरूपिणः
कोऽपि वीरश्रिया युक्तो रिपुं केशेषु चाग्रहीत् पार्ष्णिघातैर्मुष्टिघातैः पातयामास भूतले कौचिन्मत्तो शिरोघातं जग्नुतुरीतरेतरम् ततो भग्नां दैत्यसेनां दृष्ट्वा स तु सुरान्तकः अश्वं सम्प्रेषयामास सेनां सिद्धिविनिर्मिताम् अश्वेषां समाकर्ण्य केचिन्मूर्च्छा गता भुवि पतिता अश्वचरणैर्चूर्णिताश्चापरे सुराः त्रिशूलेन हताश्चान्ये खड्गेन च तथा परे बाणजालैरनेकैश्च पातयामास वैसुरान् सर्वस्मिन् हन्यमाने तु स्वसैन्ये सिद्धयस्तदा पलायनं समालम्ब्य ययो सर्वा विनायकम् पलायनं समालम्ब्य ययो सर्वा विनायकम् इति श्रीगणेशपुराणे क्रीडाखण्डे सिद्धिपराजयो नाम षष्टितमोऽध्यायः।